श्रीदत्तमानन्द अष्टकं गुरुमूर्तिं चिदाकाशं सच्चिदानन्दविग्रहं निर्विकल्पं निराभागं दत्तमानन्दमाश्रये योगातीतं गुणातीतं सर्वरक्षाकरं विभुं सर्वदुःखहरं देवं दत्तमानन्दमाश्रये अवधूतं सदानन्दं औदुम्बरसुशोभितम् अनघाप्रियं विभुं देवं दत्तमानन्दमाश्रये निराकारं निराभासं ब्रह्मविष्णुशिवात्मकं निर्गुणं निष्कलं शान्तं दत्तमानन्दमाश्रये अनसूयासुतं देवम् अत्रिवंशकुलोद्भवं दिगम्बरं महातेजम् दत्तमानन्दमाश्रये सह्याद्रिवासिनं दत्तम् आत्मज्ञानप्रदायकम् अखण्डमण्डलाकारं दत्तमानन्दमाश्रये पञ्चयज्ञप्रियं देवं पञ्चरूपसुशोभितं गुरुपरं परं वन्दे दत्तमानन्दमाश्रये दत्तमानन्दमष्टकं यः पठेत् सर्वविद्या ಜಯ ಲಭೇ ದತ್ತಿ ಕಲಂ ಯಾರ್ದಿಮವಾ ಶ್ರೀ ದತ್ತಿ ದತ್ತ ಶರಣಕ ಸಂಪೂರ್ಣ ಈ ಅಷ್ಟಕ ನಿಮಗೆಲ್ಲ ಇಷ್ಟ ಪಕ್ಷದಲ್ಲಿ ಲೈಕ್ ಮಾಡಿ ಶೇರ್ ಮಾಡಿ ಮತ್ತು ಈ ಚಾನಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು